नमस्काराः बन्धवः। अद्य कौमुद्याः तिङन्तप्रकरणे पञ्चपञ्चाशत्तमः पाठः आरभ्यते। विगतदिवसे चतुष्पञ्चाशत्तमे पाठे प्रमादात् किमपि अयुक्तं भाषितम् आसीत् तद् इदानीं शोधयामि। सकारस्य स्थाने उपसर्गात् सुनोति इति सूत्रेण सुनोत्यादीनां मूर्धन्यादेश प्रसंगे रि टु र शेषु मूर्धन्येषु प्राप्तेषु कथमः मूर्धन्यः स्यात् इति विचारणायाम् आन्तरतम्य परीक्षा निरूपण प्रसंगे उक्तमासीत् यद् अत्र आभ्यन्तर प्रयत्न कृतान्तरतम्य तया सकारस्य स्थाने षकारः किंच ऋडिकारोऽपि प्राप्नोति। यतो हि तयोः ऋडिकार षकारयोः आभ्यन्तर प्रयत्नः एक एव वर्तते। सः प्रयत्नः कः वर्तते? विवृतः, किन्तु असावधानतया मन्मुखात् निर्गतम् आसीत् ईषद् विवृतम् ऊष्मणां स्वराणां च। तथा वाक्यं नास्ति। वाक्यमस्ति विवृतम् ऊष्मणां स्वराणां च इति कौमुद्यां वाक्यमस्ति। तथा ही यत्नो द्विधा आभ्यन्तरो बाह्यश्च आद्यश्चतुर्धा। आद्यः अर्थात् आभ्यन्तरः प्रयत्नः चतुर्धा वर्तते। केते चत्वारः प्रयत्नाः सन्ति इति चेत् तत्रोक्तं स्पृष्टे शत स्पृष्ट विवृत संवृत भेदात्। तत्र स्पृष्टं प्रयतनं स्पर्शानां वर्णानां वर्तते। ईषत् स्पृष्टं अन्तःस्थानां वर्णानां वर्तते। अग्रे तत्र उक्तं विवृतम् ऊष्मणां स्वराणां च इति। ऊष्मणां श श स ह इत्येतेषां चतुर्णां वर्णानां किंच स्वराणाम् अचां प्रयत्नः एक एव वर्तते, विवृतः। अतः यथा स्थानिनः सकारस्य विवृतः प्रयत्नः तथैव अचः ऋडिकारस्यापि शलः षकारस्यापि विवृतः प्रयत्नः। अतः विवृत प्रयत्न रूपान्तरतम्यात् यथा सकारस्य स्थाने मूर्धन्यः षकारः प्राप्नोति तथैव ऋडिकारः अपि प्राप्नोति इति वस्तु तथ्यम् अस्ति। तत्र असावधानतया प्रमादात् निर्गतं मुखात् ईषद् विवृतं तत् शोधनीयम्। अतः तयोः द्वयोः मध्ये कः स्यात् इति विचारणायां पुनः बाह्य प्रयत्न कृतम् आन्तरतम्यम् अपि ग्राह्यम्। तेन किं भवति? विवार श्वासा घोष महाप्राण प्रयत्नस्य सकारस्य स्थानिनः स्थाने तादृशः एव प्रयत्नवान् विवार श्वासा घोष महाप्राण प्रयत्नवान् षकारः आदेशः भवति मूर्धन्यः, न तो ऋडिकारः। ऋडिकारस्य ते विवारादयः प्रयत्नाः न सन्ति। अतः विवृत रूप आभ्यंतर प्रयत्न साम्यात् विवारादि रूप बाह्य प्रयत्न साम्याच्च स्थानिनः सकारस्य स्थाने मूर्धन्यः षकार एव आदेशो भवति इति उक्तम्। आदेश प्रत्यययोः इति सूत्रे विवृता घोषस्य सस्य
तादृश एव सः इति इदं वाक्यम् अपि मया उक्तम् आसीत् ह्यः, किन्तु तत्र प्रमादात् ईषत् इति शब्दम् उच्चारितम् आसीत्, तत् बहिष्कृत्य पठनीयम् विवृतम् ऊष्मणां स्वराणाम्। यद्यपि भगवता भाष्यकृता नाझ्झलो इति सूत्रस्य प्रत्याख्यानाय तत्र आभ्यन्तर प्रयत्नस्य पञ्चभेदाः कथिताः, यथा लघुकौमुद्यां निरूपितम् अस्ति। स्पृष्टं प्रयतनं स्पर्शानाम् ईषत् स्पृष्टम् अन्तः स्थानाम्। अग्रे यद् वाक्यम् अस्ति विवृतम् ऊष्मणां स्वराणां च, एतस्मिन् वाक्ये ईषत् स्पृष्टम् अन्तः स्थानाम् इत्यस्मात् वाक्यात् ईषत् इत्यनुवर्त्य तत्र वाक्यभेदः क्रियते ईषद् विवृतम् ऊष्मणाम्। पुनः अग्रे स्वराणां च इत्यवशिष्यते, तत्र ईषद् विवृतम् ऊष्मणाम् इति वाक्यात् ईषत् इति अननुवर्त्य विवृतम् इत्येव अनुवर्त्य वाक्यं विधीयते विवृतम् ऊष्मणाम् विवृतम् स्वराणाम्। एवमेव किञ्चित् अयुक्तम् उच्चार्यते भाष्यते कदापि। विवृतम् स्वराणाम् ह्रस्वस्य वर्णस्य प्रयोगे संवृतम्। यदा एवं पंच आभ्यंतर प्रयत्नाः स्वीक्रियन्ते तदा नाझ्झलो इति सूत्रस्य आवश्यकता न भवति। चतुर्षु एव प्रयत्नेषु शलाम् अचां च प्रयत्नैक्ये सति अकार हकारयोः इकार शकारयोः ऋकार शकारयोः नृकार सकारयोश्च परस्परं सवर्ण संज्ञा प्राप्ता भवति। यतोहि एतयोः प्रत्येकं स्थाने अपि तुल्यः प्रयत्नः अपि तुल्यः। अतः स्थान तुल्यत्वात् प्रयत्न तुल्यत्वाच्च तुल्यस्य प्रयत्नं सवर्णम् इति सवर्ण संज्ञा प्राप्ता भवति। अकारस्य स्थानं कंठः, हकारस्यापि स्थानं कंठः। अकार हकारयोः उभयोः प्रयत्नः विवृतः विवृतम् ऊष्मणां स्वराणां च, अतः तयोः सवर्ण संज्ञा प्राप्ता। यदि तयोः सवर्ण संज्ञा स्यात् तदा किं स्यात्? कहानिः दधि हरति इत्यत्र अच्पदेन अकार सवर्णस्य हकारस्यापि ग्रहणं स्यात्, तस्मिन् हकारे अचि परे दधि इति इकारस्य यणापत्तिः स्यात्। दधि शीतलम् इत्यत्र अच्पदेन इकारेण तत् सवर्णस्य शकारस्य ग्रहणात् तस्मिन् परे दधि इति इकारस्य अशीतलम् इति शकारस्य उभयोः स्थाने सवर्ण दीर्घापत्तिः स्यात्। एवं शीतलम् इत्यत्र शकारस्य इकारस्य च उभयोः स्थाने सवर्ण दीर्घापत्तिः स्यात्। तथैव दधि षष्ठम् इत्यत्र अच्पदेन शकारस्य ग्रहणात् तस्मिन् परे दधि इति इकारस्य यणादेशापत्तिः एवं सान्द्रम् इति सकारे परे अपि यणादेशापत्तिः स्यात्। तद्वारणाय भगवता सूत्रकृता नाझ्झलौ इति सूत्रितम्। आकार सहित अच आच स च हल च आझ्झलौ न आझ्झलौ नाझ्झलौ, अर्थात आकार सहितस्य अचः हलासः सवर्ण संज्ञा न भवति। अचां हलाम एतयोः परस्परं सवर्ण संज्ञा न भवति। तथैव तत्र वाक्यापरिसमाप्ति न्यायात् अच्पदेन आकारस्य ग्रहणं नास्ति, अतः आकारस्य पृथक्तया तत्र प्रश्लेषः कृतः वर्तते। यथा अचः हलासः सवर्ण संज्ञा न भवति, तथैव आकारस्यापि हलासः सवर्ण संज्ञा न भवति। अयं प्रसंगात् पुनः अन्यः अपि प्रसंगः उत्थापितः भवतु नाम। संशोधनं जातं, तत्र वाक्यम् अस्ति विवृतम् ऊष्मणां स्वराणां च। यदि प्रयत्न भेदः स्वीक्रियते, पंच प्रयत्नाः स्वीक्रियन्ते, तदा अचां शलां च परस्परं प्रयत्न भेदात् सकारस्य स्थानिनः शलः आभ्यन्तर प्रयत्नः
कः अस्ति ईषद् बिभृतम् अचः ऋकारस्य प्रयत्नः कः अस्ति बिभृतं तदा प्रयत्न भेदात् ऋकारस्य प्राप्तिर् न भविष्यति तदा तु आभ्यंतर प्रयत्न मात्र ग्रहणेन सकारस्य स्थाने मूर्धन्यः शकारः सेत्स्यति यदा बाह्य प्रयत्न कृत आन्तरतम्य परीक्षायाः अवसरो न भविष्यति भवतु नाम। इदानीम् अग्रे रसरामः सुनोति इत्यत्र श्नु विकरणस्य निर्देशः किमर्थः कृतः इति उक्तं यः एकः शु धातुः शु प्रसवैश्वर्ययोः द्वादौ वर्तते शब् विकरणः तस्य निवृत्त्यर्थम् अपरः शु धातुः अदादौ वर्तते लुग् विकरणः अर्थः स एव शु प्रसवैश्वर्ययोः ततयोः निवारणार्थम् अतः तयोः षत्वं न भवति परिसवति परिसौति अनुसवति अनुसौति एतेषु षत्वं न भवति सुनोतेरेव भवति परिशृणोति अधिशृणोति अतिशृणोति निशृणोति विशृणोति एतेषु प्रयोगेषु यः शु धातुः स्वादिः श्नु विकरणः तस्य षत्वं भवति। अग्रे अस्ति सुबतिः सुबतिः इति रूपम् अस्ति शु प्रेरणे इत्यस्य धातोः श विकरणस्य श विकरणं भवति तुदादौ तुदादौ तुदादिगणीयः अयं धातुः कः धातुः शु प्रेरणे इति धातुः तस्य लटि रूपं भवति सुबति। अत्रापि श विकरण निर्देशः अन्ययोः शु धातुओः व्यावृत्त्यर्थः यथा शु धातुः त्रिषु स्थानेषु वर्तते तथैव अयं शु ऊकारान्तः धातुरपि त्रिषु स्थानेषु वर्तते एकः तुदादौ श विकरणः अन्यः अदादौ लुग् विकरणः शूं प्राणी गर्भ विमोचने यस्य रूपं भवति लटि सूते आत्मनेपदी वर्तते ङित्वात् अन्यश्च शन विकरणः दिवादौ वर्तते शूं प्राणी प्रसवे अयमपि ङित्वात् आत्मनेपदी तस्य रूपं भवति सूयते मया अध्यक्षेण प्रकृतिः सूयते सचराचरम् अनयोः लुग् विकरण शन विकरणयोः शु धातुओः व्यावृत्तिः भवति श विकरणस्य ग्रहणेन अतः तयोः षत्वं न भवति। अधिसूते अधिसूयते अभिसूते अभिसूयते परिसूते परिसूयते एतेषु प्रयोगेषु षत्वं नास्ति। कुत्र भवति सुबति इत्यत्र अभिशुभति अत्र षत्वं भवति। अभिशविता अभिशविष्यति सविता सविष्यति इति लुटि लृटि च रूपं है त्रयाणाम् अपि धातूनां समानमेव। यत्र षत्वं वर्तते तत्र ज्ञातव्यम् अयं तौदादिकः शु धातुः वर्तते। यत्र षत्वं नास्ति तत्र बोद्धव्यं यत् अयं सु धातुः तौदादिकः नास्ति अपितु दैवादिको वा आदादिको वा वर्तते। सुबति इत्यस्य अर्थः अवगतः। उदाहरणम् अभिशृणोति इत्यादिः। अग्रे वर्तते स्यति स्यति इति शन विकरणस्य निर्देशः। शन विकरणः धातुः वर्तते शो अंतकर्मणि शोपदेशः धातोः आदेः शकारस्य दन्तसकारः धात्वादेः शासः इत्यनेन भवति। सो इति धातुरस्ति कस्मिन् अर्थे
अंतकर्मणि अंतक्रियायाम नाशयति स्यति अर्थात नाशयति। शनि परे धातु ओकारस्य लोपो भवति। ओतः शनि इति सूत्रं वर्तते। किं सूत्रमस्ति? ओतः शनि, शनि परे धातोः ओकारस्य लोपो भवति। धातौ केवलं सकारः अवशिष्यते। य इति शनः अस्ति, ति इति प्रत्ययः, स्यति स्यतः स्यन्ति इत्यादीनि रूपाणि भवन्ति। अस्य धातोः सकारस्य उपसर्गस्थात् निमित्तात् परस्य षत्वं भवति। अभिष्यति, परिष्यति, अधिष्यति, अनुष्यति एवमेव। अन्येष्वपि लकारेषु लुटि अभिशाता, लृटि अभिशास्यति एवं रूपं भवति। स्यति इत्यनन्तरं वर्तते स्तौतिः। स्तौतिः अर्थात् लुग् विकरणः वर्तते। स्तु धातुः ष्टुय स्तुतौ शोपदेशः वर्तते। धातोः षकारस्य दन्त्यादेशे कृते निमित्तापाये नैमित्तिकस्याप्यपायः इति ष्टुत्व निवृत्तौ स्तु इति रूपं भवति, धातुरूपं। स्तुतौ अर्थे वर्तते। अस्यापि धातोः सकारस्य मूर्धन्यादेशो भवति उपसर्गस्थात् निमित्तात् परत्वे सति। यथा अभिष्टौति, प्रतिष्ठौति, परिष्टौति, अनुष्टौति। ष्टौति स्तु धातोः उभयपदित्वात् परस्मैपदे रूपमस्ति। लटि लकारे प्रथम पुरुषैकवचने स्तौति इत्यपि रूपं भवति। ईडागमस्तत्र विकल्पेन भवति। हलादेः सार्वधातुकस्य तु रु स्तु शम्यमः सार्वधातुके इति सूत्रेण ईडागम पक्षे रूपं भवति स्तवीति। परस्मैपदे रूपद्वयम्। ईडागम पक्षे स्तवीति, ईडागमाभावे स्तौति। आत्मनेपदी अपि वर्तते। हित्वात् उभयपदी अस्ति। ष्टुयि स्तुतौ इति धातुरस्ति। अतः आत्मनेपदे रूपं भवति ईडागम पक्षे स्तुवीते, ईडागमाभावे स्तुते। तो सर्वेषु एषु रूपेषु उपसर्गस्थात् निमित्तात् परत्वे सति सकारस्य स्थाने षत्वं भवति। अभिष्टौति, अभिष्टवीति, अभिष्टुते, अभिष्टुवीते। लुटि अभिष्टोता, लृटि अभिष्टोष्यति इत्येवं प्रकारेण रूपाणि भवन्ति। स्तौति इत्यनन्तरं किं वर्तते? स्तोभति। स्तोभति इत्यनेन ष्टुभु स्तंभे इति धातुः अस्ति। शोपदेशः अस्ति। धात्वादेः सः इति मूर्धन्यस्य स्थाने दन्त्यादेशे ष्टुत्व निवृत्तौ स्तुभ इति रूपं भवति। भकारान्तः धातुरस्ति स्तुभ। अयम् आत्मनेपदी वर्तते अन्दात्यत्वात्। ष्टुभ स्तंभे इति धातुः अस्ति। तस्य लट् रूपं भवति स्तोभते। अस्य स्तोभते इति धातुरूपस्य सकारस्य स्थाने उपसर्गस्थात् निमित्तात् परत्वे सति मूर्धन्यादेशो भवति। विष्टोभते, परिष्टोभते, निष्टोभते, अधिष्टोभते, प्रतिष्ठोभते इत्यादि रूपेण। स्तोभति इत्यस्य अर्थः स्पष्टः। स्तोभति इत्यनन्तरं वर्तते स्था। स्था धातु। स्था गति निवृत्तौ शोपदेशः अस्ति। मूर्धन्यस्य स्थाने धात्वादेः सहसा इति दन्त्यादेशे ष्टुत्व निवृत्तौ स्था इति धातुरूपं जायते। तस्य स्था धातोः सकारस्य
उपसर्गस्थात् निमित्तात् परत्वे सति मूर्धन्यादेशो भवति। सकारस्य मूर्धन्ये कृते ष्टुत्वेन ठकारस्य ठकारः भवति। तर्हि अस्य लटि उदाहरणं नास्ति, यतोहि लटि तु शपि परे स्था धातोः स्थाने तिष्ठादेशो भवति। तिष्ठति इति रूपं जायते, तत्र उपसर्गस्थात् निमित्तात् परः सकारः नास्ति। उदाहरणं भविष्यति लुटि, लृटि, अधिष्ठाता। लुटि त्रिचि प्रत्यय अपि, लुटि अपि। लृटि अधिष्ठास्यति, परिष्ठाता परिष्ठास्यति, अनुष्ठाता अनुष्ठास्यति। अनुष्ठानम अनुष्ठानम उच्यते, तत्र अनुपर अनु इति उपसर्गात् परः स्था वर्तते। स्था धातुः ल्युटि स्थानम, अनुस्थानम सकारस्य अनेन सूत्रेण मूर्धन्यादेशे ष्टुत्वे अनुष्ठानम। प्रतिष्ठानम, परिष्ठानम, अधिष्ठानम, अधिष्ठाता अनुष्ठाता एतादृशानि रूपाणि भवन्ति। तेन तु परिस्थितिः परिस्थितिः इति शब्दः श्रुतः, अत्रापि षत्वेन भाव्य। परि इति उपसर्गः, तत्र इन् वर्तते इकारः, तस्मात् परः स्था धातुः अस्ति। तिङन्तः स्थितिः, स्था धातुः क्तिनि प्रत्यये स्थितिः इति रूपम्। परिस्थितिः अत्र परि इति उपसर्गात् परस्य स्था धातोः सकारस्य यदि षत्वं स्यात् तदा ष्टुत्वे किं रूपं स्यात्? परिस्थितिः। किन्तु अस्माभिः प्रयुज्यते परिस्थितिः। किं प्रयुज्यते? परिस्थितिः इति प्रयुज्यते। तत्र षत्वं किमर्थं न भवति इति प्रश्नः अस्ति। भवतां मनसि आगतः अयं प्रश्नः? तत्र विद्वांसः विचारयन्ति, यदि परि इति उपसर्गः अनर्थकः अर्थविशेषरहितः स्वीक्रियते तदा तस्य उपसर्गसंज्ञा बाधो भविष्यति। उपसर्गसंज्ञा बाधकं सूत्रम् अस्ति, येन कर्म प्रवचनीय संज्ञा विधीयते। किं तत् सूत्रम्? येन सूत्रेण अनर्थकस्य परेः कर्म प्रवचनीय संज्ञा क्रियते, तया कर्म प्रवचनीय संज्ञया गत्युपसर्ग संज्ञयोः बाधो भवति। स्मर्यते तत् सूत्रम्? कारक प्रकरणे अधीतम्। अधिपरि अनर्थकौ इति सूत्रं वर्तते। किं भवति अनेन सूत्रेण? अनर्थकस्य अधि इत्यस्य अनर्थकस्य परि इत्यस्य च कर्म प्रवचनीय संज्ञा भवति। कर्म प्रवचनीय संज्ञा गति संज्ञाम् उपसर्ग संज्ञाम् च बाधते। यस्य कर्म प्रवचनीय संज्ञा भवति तस्य गति संज्ञा न भवति, उपसर्ग संज्ञा च न भवति। उपसर्गः क्रियायोगे गतिश्च आभ्यां सूत्राभ्यां या उपसर्ग संज्ञा गति संज्ञा विधीयते तस्याः संज्ञायाः अपवादभूता वर्तते कर्म प्रवचनीय संज्ञा। तत्र उदाहरणं किं दत्तमस्ति? अधिपरि अनर्थको इति सूत्रे अध्यागच्छति, पर्यागच्छति, अधि आगच्छति, परि आगच्छति। अत्र यः अर्थः आगच्छति इत्यस्य स एव अर्थः अध्यागच्छति इत्यस्यापि पर्यागच्छति इत्यस्यापि। अतः अधि इति उपसर्गस्य कोऽपि विशेषः अर्थः नास्ति।
तस्य उपसर्गस्य प्रयोगेण धात्वर्थे किमपि वैलक्षण्यं न याति। आगच्छति पर्यागच्छति एक एव अर्थः। अतः परि इत्यस्य कोऽपि अर्थः तत्र अस्ति, अर्थविशेषः अस्ति नास्ति। अतः अयं परिशब्दः अनर्थकः। अनर्थकत्वात् अधिपरि अनर्थको इत्यनेन गतिसंज्ञाम् उपसर्गसंज्ञां च बाधित्वा कर्म प्रवचनीय संज्ञा भवति। तया कर्म प्रवचनीय संज्ञया किं तेन किं भवति? उदाहरणं दत्तम्, अध्यागच्छति पर्यागच्छति। अत्र अधि इत्यस्य परि इत्यस्य च उपसर्गसंज्ञायाः गतिसंज्ञायाश्च बाधे सति गतिर्गतौ इति सूत्रेण निघातो न भवति। निघात विधायकं सूत्रं वर्तते गतिर्गतौ। गतौ परे गतौ परे सति किं भवति? पूर्वस्य गतेः निघातो भवति। तस्य निषेधः अनेन क्रियते। गतौ परे गतेः निघातो न भवति। तत्र उदाहरणम्। अत्रापि परिस्थिति शब्देपि अध्यागच्छति पर्यागच्छति इति वत् यह अर्थः स्थिति शब्दस्य स एव अर्थः परिस्थिति शब्दस्यापि इति यदा स्वीक्रियते तदा परि इति अनर्थकः भवति। अनर्थकत्वात् तस्य अधिपरि अनर्थकौ इत्यनेन कर्म प्रवचनीय संज्ञा भवति। तेन उपसर्ग संज्ञायाः बाधो भवति। अतः उपसर्ग संज्ञायाः अभावे यदा परि इति उपसर्गः एव नास्ति तदा उपसर्गात् शृणोति इति सूत्रं प्रवर्तेत न प्रवर्तते। परि इति अत्र उपसर्गः एव नास्ति। अतः तस्मात् परस्य स्था धातोः सकारस्य मूर्धन्यादेशो न भवति इति विदुषां समाधानं वर्तते। परन्तु यदा परि इति उपसर्गः सार्थकः स्वीक्रियेत तदा तु भविष्यत्येव षत्वं षत्वेष्टुत्वं परिस्थितिः इति रूपं स्यात्। प्रयुञ्जते दाक्षिणात्याः परिस्थितिः इति। अस्माभिस्तु परिस्थितिः इत्यस्य यः अर्थः स एव अर्थः परिस्थितिः इत्यस्य। अनर्थकः नास्ति इति यदा मन्यते परिशब्दः परितः स्थितिः परिस्थितिः तदा भवति। एवं स्था धातोर्निरूपणं जातं। स्था इत्यस्य अग्रे वर्तते सेनय। सेनय इति नाम धातुः वर्तते। नाम धातुः नाम प्रातिपदिकम्। तस्मात् धात्वर्थे प्रत्यये कृते सति यह धातुः संजायते स नाम धातुः। नाम धातु प्रकरणं पठिष्यन्ति भवन्तः। कदा कदा कस्मिन् कस्मिन् अर्थे कस्मात् कस्मात् प्रातिपदिकात् कस्मिन् कस्मिन् प्रत्यये कृते सति नाम धातवः जायन्ते इति पठिष्यन्ति। आत्मनः पुत्रम् इच्छति पुत्रीयति। पुत्रीय इति नाम धातुः। पुत्र शब्दात् क्यचि प्रत्यये क्यचि च इति अकारस्य ईत्वे पुत्रीय इति धातुः संजायते। येन भवति धातु संज्ञा सनाद्यन्ता धातवः। सनाद्यन्ताः सनादि सनादयः ये प्रत्ययाः सन्ति तदन्तानां धातु संज्ञा भवति। सनादयः प्रत्ययाः स्मर्यन्ते। था चार क्विब णिज यंगौ तथा यगाय इयं णिंग चेति द्वादशामी सनादयः। सनादयः प्रत्ययाः द्वादश संख्यकाः सन्ति। सन क्यच काम्यच इत्यादयः। अत्र सेनय इति नाम धातुः कथं भवति? सेनया अभियाति इत्यस्मिन् अर्थे सेना इति प्रातिपदिकात् सेना शब्दात् णिच् प्रत्ययः भवति। धात्वर्थे अभियाति इत्यर्थे णिच् प्रत्ययो भवति। सूत्रमस्ति सत्यापपाश रूप वीणा तूल श्लोक सेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच्।
सुरादिभ्यस्तु स्वार्थे भवति, सत्यादिभ्यः धात्वर्थे भवति। सत्यं करोति सत्यापयति, एवं सेनया अभियाति अभिषेणयति। सेना शब्दात् णिचि, णिचि परे सेना इत्यस्य आकारस्य लोपे इष्टवत्वात् ति लोपे सेन इ सम्मेलने सेनि, सेनि इति ण्यन्तः धातुः भवति सनाद्यन्ता धातवः इत्यनेन। तत्र सनादिषु णिः अपि वर्तते। सन क्यच काम्यच क्यं क्यशो था चार क्विब णिज यङौ तथा णिजन्तानां धातु संज्ञा भवति। णिजन्तत्वात् सेनि इत्यस्य धातु संज्ञा, धातु संज्ञायां लरादिषु लकारेषु तानि तानि सर्वाणि रूपाणि भवन्ति। लटि प्रथम पुरुष एक वचने टीपी कर्तरि शप इति शपि, शपि परे सेनि इति धातुः इकारस्य सार्वधातुकार धातुकयोः इति गुणे एकारे, एकारस्य अयादेशे सेनयति इति रूपम्। तत्र अभि इत्युपसर्ग योगे अभि सेनयति। अत्र अति अभि इत्यत्र उपसर्गस्थात् निमित्तात् इकारात् परस्य सेनय धातुः सकारस्य मूर्धन्यादेशो भवति। सकारस्य मूर्धन्ये कृते तस्मात् परस्य नकारस्य अट्कुब्बाङ् इत्यनेन णत्वम् अपि भवति। अभिषेणयति इति रूपं सिद्धं भवति। अद्य एतावत् पर्यन्तम् एव तिष्ठतु। अग्रे सेद सिच संज स्मञ्जाम् इत्येतेषां धातूनां उदाहरणानि श्वः वक्ष्यन्ते। ओम शान्ति शान्ति शान्तिः।